जगन्नाथचरितम् मूर्तिचौर्यम्। तस्मिन् दिने रात्रौ ललिता वार्तालापं कुर्वती पितरं निवेदितवती यत् मम पतिः एकवारं गुहास्थं देवं द्रष्टुम् इच्छति इति। विश्वावसुः पुत्रीं कोपेन दृष्टवान्, किन्तु किमपि न उक्तवान्। ललिता क्षणकालस्य मौनस्य अनन्तरं पितरं पृष्टवती, तात, अहं भवतः अद्वितीयः सन्तानः अस्मि खलु? यं भगवन्तं भवान् पूजयन् अस्ति तस्य पूजां भवदनन्तरं कः करिष्यति? भवतः जामात्रा विद्यापतिना एव खलु करणीयं तत्? एवं स्थिते तस्मै देवं प्रदर्शयामः चेत् का हानिः इति। पुत्री, भवत्याः पतिः अस्मिन् अरण्यप्रदेशे चिरकालं तिष्ठेत् इति विश्वसिति वा भवती? इति पृष्टवान् विश्वावसुः। तात, भवान् तं पुत्रवत् प्रीत्या यदि पश्येत् तर्हि सः इतः कुत्र वा गच्छेत्? अत्रैव तिष्ठेत् सः इति उक्तवती ललिता। पुत्री, भवती जानाति एव यत् विद्यापतिः भिन्ने परिसरे जातः। तदीयाः आचारविचाराः संस्कृतिः च भिन्नाः एव इति। तथापि भवत्याः सन्तोषार्थम् अहं तस्मै देवं प्रदर्शयिष्यामि इति वदन् विश्वावसुः पुत्र्याः शिरसि प्रीत्या हस्तं स्थापितवान्। भगवतः पूजायाः दायित्वम् अन्यस्मै यदा दीयते तदा एव गुहां प्रति गन्तुं मार्गस्य प्रदर्शनम् इति तु सम्प्रदायः। विश्वावसुः एतस्य नियमस्य भङ्गः कर्तुं न इच्छति। अतः सः विद्यापतिम् उक्तवान्, भवते अहं देवं प्रदर्शयामि चेदपि गुहां प्रति मार्गं न प्रदर्शयामि इति। विद्यापतिः एतत् अङ्गीकृतवान्। अनन्तरदिने विश्वावसुः यथा पूर्वं सूर्योदयतः एकघण्टां यावत् पूर्वम् उत्थितवान्। देवदर्शनार्थं सिद्धः जातः च। अनन्तरं विद्यापतेः नेत्रे बद्धे विद्यापतेः दक्षिणहस्तं गृहीत्वा गुहां प्रति प्रस्थितवान् विश्वावसुः। विद्यापतिः वामने हस्ते पूर्वम् एव सर्षपान् गृहीतवान् आसीत्। सः गच्छन् तान् सर्षपान् मार्गे पातयन् गतवान्। एवं विद्यापतिः गुहापर्यन्तम् अपि सर्षपं पातितवान्। गुहासमीपं गत्वा विश्वावसुः विद्यापतिं प्रति, इदानीम् आवां गुहासमीपम् आगतौ स्वः, शिरः अवनमय्य गुहां प्रविशतु इति उक्त्वा गुहां प्रविश्य विद्यापतेः नेत्रयोः बन्धनम् अपनीतवान्। विद्यापतिः नेत्रे उद्घाट्य दृष्टवान्। सर्वत्र अन्धकारः दृष्टः तेन। ततः मन्दं मन्दं प्रकाशः अपि दृष्टः। गुहायां स्थितायाः शिलामय्याः वेदिकायाः उपरि विद्यापतेः दृष्टिः पतिता। विश्वावसुः वेदिकायां पुष्पाणि अर्पयन् आसीत्। अकस्मात् गुहायां नीलः प्रकाशः उत्पन्नः। अपरस्मिन् क्षणे वेणुं वादयतः कृष्णस्य आकारः दृष्टः विद्यापतिना। सः आनन्देन आश्चर्येण च अप्रयत्नेन एव उक्तवान्, अहो इति। किं जातं वत्स इति विद्यापतेः स्कन्धे प्रीत्या स्वस्य हस्तं स्थापयन् पृष्टवान् विश्वावसुः। विद्यापतिः मन्दहासं प्रकटितवान् तावदेव, किमपि न उक्तवान् सः। किं जातं भवतः? स्वप्नं पश्यन् इव स्वप्ने किमपि दृष्टम् इव दृश्यते भवान्। किं प्रवृत्तम् इति पृष्टवान् विश्वावसुः। किमपि न जातं श्रीमन् इति उक्त्वा पुनरपि मौनम् आश्रितवान् विद्यापतिः। विद्यापतिः आश्चर्यपूर्वकं प्रकटितस्य ध्वनेः कारणं वक्तुं न इच्छति इति ज्ञातवान् विश्वावसुः।
अतः सः पुनः किमपि न पृष्टवान्। अनन्तरं तौ ततः प्रस्थितवन्तौ। यथा गुहां प्रति आगमनसमये नेत्रबन्धनं कृतम् आसीत्, तथैव प्रतिगमनसमये अपि विद्यापतेः नेत्रयोः बन्धनं कृतवान् आसीत् विश्वावसुः। प्रत्यागतवन्तं पतिं पृष्टवती ललिता, गुहायां भवता किं दृष्टम् इति। तदा विद्यापतिः वस्तुस्थितिं गोपयन् उक्तवान्, अन्धकारमय्यां तस्यां गुहायां किं वा दृश्येत, विशिष्टं किमपि न दृष्टं मया इति। गुहायाम् अलौकिकम् अपूर्वं च यद् दृश्यं द्रष्टुं तद्विषये पत्नीं प्रति कथनम् अनुचितम् इति भावयति विद्यापतिः। अतः तत् रहस्यम् आत्मनि एव गोपितवान् सः। दैवप्रेरणया महाराजः इन्द्रद्युम्नः भाविजनानां हितार्थं महत्कार्यं साधयितुं दीक्षां गृहीतवान्। तदङ्गतया च मयि महत्दायित्वम् आरोपितवान् सः। एवं कार्यसाधनार्थं प्रस्थितः अहं कथमपि अत्र स्थितः ललितां परिणीतवान् चापि। महाराजस्य कार्यस्य साधनं मम आद्यं कर्तव्यम्। तया दृष्ट्या ललितां प्रति गुहायां प्राप्तस्य अनुभवस्य अकथनम् एव वरम् इति आलोचितवान् विद्यापतिः। पुनः अन्यः विचारः आगतः तस्य मनसि। ललितां प्रति आकथनेन समस्या परिहृता तु न भवति। विश्वावसुना पूज्यमानः देवः श्रीकृष्णः एव। राजधानीं प्रति एतस्याः मूर्तेः नयनं मम कर्तव्यम्। किन्तु मूर्तिम् एवं नयामि चेत् अहं विश्वासद्रोही न भवेयं वा? विश्वावसोः वचनं किम् उचितं स्यात् इति। किं कृतं चेत् उचितं स्यात् इति गाम्भीर्येण चिन्तयति विद्यापतिः। अत्रान्तरे अन्योऽपि विचारः मनसि आगतः। विश्वावसुः मयि पूर्णतः विश्वासं न स्थापितवान् आसीत्। अतः एव सः नेत्रबन्धनपूर्वकं मां गुहां नीतवान्। एवं स्थिते गुहायां स्थिता मूर्तिः मया नीता चेत् न कोऽपि अधर्मः इति। एवम् आदिनं चिन्तयति विद्यापतिः। चिन्तनकारणतः दिने आहारदिषु अपि अनासक्तिः। रात्रौ च निद्रा न प्राप्यते। किन्तु केवलेन निरन्तरचिन्तनेन समस्यायाः परिहारः तु न भवति खलु, अनुवर्तते।